ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः। ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः।
ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः ॐ अपवित्रपवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सा बाह्याभ्यन्तरशुचिः